अथ श्री सूर्याष्टोत्तर शतनामस्तोत्रम् दौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमान् जह कालो मृत्युर्दाता प्रभाकरः पृथिव्यापश्च तेजश्च खम्बायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधङ्गारक एव च इन्द्रो विवस्वन् दीप्तांशुः शुचिः शौरिः शनैश्चराः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमाः वैद्युतो जाठरश्चाग्निरैन्दनस्तेजसम्पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कला काष्ठा मुहूर्तश्च क्षपायामस्तथा क्षणः संवत्सर करोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ता व्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोंशंश्च जीमुतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्नि सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतो मुखः जयो विशालो वरदः सर्वभूतान्निषेवितः मनः सुपर्णभूतादिः शिग्रगः प्राणधारणः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं स्वर्गद्वारं मोक्षद्वारं त्रिविष्टपं दाहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वैकीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयम्भुजा सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करम् सूर्योदयेयः सुसमाहितः पठेत् सपुत्रदारन् धनरत्नसञ्चयान् लभेत् जाति स्मरतान्तरः सदा धृतिं च मेदं च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तये शुद्धमनः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत् कामन् मनसा यथीप्सितान् इति श्रीमहाभारते वनपर्वणि दौम्ययुधिष्ठिरसंवादे श्रीसूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् श्रीसूर्यनारायण अर्पणम् अस्तु।